वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः हार्दं स्वागतं समर्पयामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थराष्ट्रीय संस्कृतविद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्रीप्रत्ययप्रकरणम् अविभावप्रकरणञ्च समाश्रित्य दशमं पत्रं यत् प्रवर्तते तत्र स्त्रीप्रत्ययप्रकरणे वर्णादनुदात्तात्तोपधात्तो नः इत्यारभ्य सूत्रत्रयस्य विचारः करिष्यते। अस्य पाठस्य मुख्याः अंशाः एवं सन्ति। प्रस्तावना, उपोद्घातः, वर्णादनुदात्तात्तोपधात्तो नः इति सूत्रार्थविचारः। ततः परम् अन्यतोङीष् इति सूत्रार्थविचारः। तदनु षिद्गौरादिभ्यश्च इति सूत्रार्थविचारः। ततः परम् एतेषां त्रयाणां सूत्राणाम् अर्थस्य विचारणात् परं यः अर्थः सम्पन्नः तस्य अर्थस्य संग्रहरूपेण पाठस्य सारः इति नाम्ना निरूपयिष्यते। अतीते पाठे सप्तानां सूत्राणाम् अर्थविचारः कृतः। तद्यथा अन्तर्वत्पतिवतोर्नुक्। अत्र अन्तर्वत् इति शब्दः, पतिवत् इति शब्दः अनयोर्द्वयोः नुगागमः उक्तः। अन्तर्वत् इति निपातः, अन्तरस्ति अस्यां गर्भः इति अन्तर्वत्नि इत्यस्मिन् अर्थे। एवं पतिवत् इति शब्दोऽपि तत्र वस्तुतः पतिमत् इति मादुबधाय सूत्र तत्र मकारेण तत्र मकारः श्रूयेत किन्तु मकारस्थाने वकारः भवति निपातनात् निरूपयिष्यते। ततः परं पत्युर्णो यज्ञसंयोगे अर्थे पति इत्यत्र इकारस्य स्थाने नकारादेशविधायकं सूत्रमिदं यथा वसिष्ठस्य पत्नी इति। ततः विभाषा सपूर्वस्य नित्यं सपत्न्यादिषु पूतकृतोरैच वृषा कप्यग्निकुसिदानामुदात्तः मनोरौवा इत्येवम् आहत्य सप्तानां सूत्राणाम् अर्थः विचारयिष्यते अस्मिन् पाठे। वर्णादनुदात्तात्तोपधात्तो नः इति सूत्रार्थविचारः। एतत् सूत्रसम्बद्धवार्तिकार्थविचारः त्रीणि शब्दविचार अवसरे दीक्षितमतनिराकरणम्, अनुपसर्जनात् इति तदन्तविशेषणमेव इति भाष्यप्रामाण्ये निरूपणम्, अन्यतोङीष् इति सूत्रार्थविचारः, षिद्गौरादिभ्यः सूत्रार्थविचारः इत्येते अंशाः परिशीलयिष्यन्ते। आदौ वर्णादनुदात्तात्तोपधात्तो नः इति सूत्रस्य लघुव्याख्यानं कुर्मः। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे 39तमं सूत्रमिदं वर्णादनुदात्तात्तोपधात्तो नः। वर्णात् अनुदात्तात् तोपधात् तः नः इति पदविभागः पंचपदमिदं सूत्रं। पुनः श्रूयतां। वर्णात् अनुदात्तात् तोपधात् तः नः इति। अत्र तोपधात् इत्यत्र तः उपधा यस्मिन् तत् तोपधं तस्मात् तोपधात् इति बहुव्रीहि समासः। अत्र ज्ञाप्रातिपदिकात् स्त्रियाम् अर्वसर्जनात् इत्यधिकारत्रयम् आयाति। संख्याव्ययादेर्ङीप् इति सूत्रात् ङीप् इति पदमनुवर्तते। मनोरौवा इत्यस्मात् वा इति पदम्। वर्णशब्दः अस्मिन् सूत्रे शुक्लादिवर्णपरः, शुक्ला रक्तानील इत्येवं वर्णपरः भवति। कोशः एवं वदति वर्णो द्विजादौ शुक्लादौ स्तुतौ वर्णं तु चाक्षरे इति। वर्णशब्दः यदा पुंलिङ्गे द्विजादौ नाम द्विजः क्षत्रियः वैश्यः शूद्रः
ब्राह्मणवर्णः क्षत्रियवर्णः इत्येवं तत्र वर्णशब्दः द्विजादौ वर्तते। एवं शुक्लादौ इतः पूर्वमुक्तं शुक्ला रक्ता पीता श्यामा एवं स्तुतिः इत्यस्मिन् अर्थे वर्णशब्दः वर्तते पुंलिङ्गे इति। वर्णम् इति नपुंसकलिङ्गे शब्दः वर्तते अक्षरे इत्यस्मिन् अर्थे इति कोशकाराणाम् आशयः भवति। वर्णवाची यः अनुदात्तान्तः तकारोपधः तदन्ताद् अनुपसर्जनात् वा ङीष् तकारस्य नकारादेशश्च इति सूत्रार्थः विकल्पेन भवति। यथा एत इति प्रातिपदिकम् अत्र वर्णानां तणति नितान्तानाम् इति फिट् सूत्रेण एत इति आद्युदात्तः शब्दः वर्तते। आद्युदात्तः इत्युक्ते अन्तः अनुदात्तः भवति, अनुदात्तं पदमेकवर्ज्यम् इति। अनन्तरम् अयं तकारोपधः अस्ति इति अस्य सूत्रस्य प्रवृत्तौ यानि निमित्तानि अपेक्षन्ते तेषां सर्वेषां सद्भावात् अनेन सूत्रेण विकल्पेन ङीप् भवति। एवं तत्र तकारस्य स्थाने नकारादेशो भवति। तेन एन इ यस्य चकारलोपे एनी पक्षे नाम यदा ङीप् यदा च नकारादेशो न भवति तदानीम् एतशब्दात् टापि एता इति। एवमेव रोहिणी रोहिता रोहित इत्यस्मात् प्रातिपदिकात् अनेन सूत्रेण ङि प्रत्यये तकारस्य नकारादेशे अट्कुप् सूत्रेणत्वे च रोहिणी इति। तदभावपक्षे नाम ङीप् नकारे अभावपक्षे अजादष्टापि सूत्रेण तापि रोहिता इति भवति। अत्र फिट् सूत्रं कथं वर्तते? फिट् सूत्रं नाम एवं फिट् नाम प्रातिपदिकं फिट् इति। प्राचीनानां वैयाकरणानाम् इयं संज्ञा वर्तते फिट् इति। कस्य इयं संज्ञा इत्युक्ते प्रातिपदिकस्य इति। अतः फिट् सूत्रमिदमेकं वर्तते वर्णानां वर्णवाचकानां कीदृशवर्णवाचकानां त इति अन्त यत्र श्रूयते न ति नि त इत्येवं रीत्या नाम पञ्चनिमित्तानि अत्र स्वीकृतानि। तशब्दः यत्र अन्ते श्रूयते ण इति अकारसहितः यत्र श्रूयते एवं ति नि एवं त हल्मात्रं यत्र श्रूयते तत्र आद्युदात्तत्वं विहितम्। अतः क्रमेण उदाहरणानि ता इत्युक्ते एतः इति, न शोणः, एवं ति शिति, नि पृश्नि, त तकारान्त इत्युक्ते पृषत् इति। एवं स्थिते सम्प्रति शिति इति शब्दः वर्तते। पूर्वं किमुक्तं वर्णानां तणितिरितान्तानाम्, अतः इयं ति इति वर्तते वर्णवाची, तकार उधा वर्तते। अनन्तरं भवदुक्तरीत्या वर्णानां तणितिरितान्तानाम् इति आद्युदात्तः इत्युक्ते अन्तः अनुदात्तो भवति। सर्वाणि निमित्तानि सन्ति, किन्तु अत्र अजाद्यदष्टापि सूत्रात् अतः इत्यनुवर्तते। अकारान्तादेव प्रातिपदिकात् इदं कार्यं प्रवर्तते इति। शिति इति शब्दस्तु अकारान्तः नास्ति इकारान्तः इति हेतोः अत्र ङीप् एवं नकारादेशश्च न प्रवर्तते। अनन्तरम् अनुदात्तान्तात् इत्युक्तं तेन श्वेत इति शब्दः वर्तते। पूर्वमुक्तया रीत्या श्वेत इति अकारान्तः अस्ति, तकारोपदः वर्तते, वर्णवाची च अस्ति, किन्तु अनुदात्तान्तः यन्नास्ति। कुतः इत्युक्ते घृतादीनाञ्च पुनः फिट् सूत्रं। तेन फिट् सूत्रेण अयम् अन्तोदात्तः भवति, अनुदात्तान्तः नास्ति इति हेतोः अत्र न इदं सूत्रं प्रवर्तते। अत्र वार्तिकानि यथा पिशङ्गादुपसङ्ख्यानम् इति। पिशङ्ग इति शब्दः यद्यपि वर्णवाची वर्तते किन्तु अन्तोदात्तः वर्तते इति हेतोः अनुदात्तान्तत्व अभावात् न प्राप्तं। किञ्च पिशङ्ग इति तोपदः नास्ति। जाग्रते श्वरितां पिशङ्गशब्दः यद्यपि वर्णवाची किन्तु तकारोपदः नास्ति। किञ्च लघावन्ते द्वयोस्य बहुवचो गुरुः
इति फिट् सूत्रेण अयम् अन्तोदात्तः भवति अन्तः अनुदात्तः नास्ति इति हेतोः सूत्रेण वर्णादनुदात्तातोपधात्तो नः इति प्रकृतसूत्रेण ङीप् न प्राप्त इति हेतोः वार्तिकारैः पिशङ्गादुपसङ्ख्यानम् इति वार्तिकमारब्धं तेन पिशङ्गी इति भवति नाम अनेन वार्तिकेन केवलम् अत्र ङीबे विधीयते इति वार्तिकान्तरम् असितपलितयोर्न असिता पलित असित पलित सर्वाणि निमित्तानि सन्ति नाम अन्त अनुदात्तत्वं वर्तते तकारोपदः वर्तते वर्णवाची अकारान्तश्च किन्तु वार्तिकेन निषेधः कृतः असित पलित अनयोर्द्वयोस्तु विषये इदं न प्रवर्ति इत्युक्ते असिता टाबेव पलिता इति टाबेव भवति अनन्तरं वार्तिकं छन्दसि कनमेके इति छन्दसि वेदे असित पलित इति द्वयोः शब्दयोः यत्र अन्ते त इति शब्दः श्रूयते तस्य स्थाने क्न आदेशः भवति ङीप् च भवति तथा च असित पलित इदानीम् अनेन वार्तिकेन अत्र क्न आदेशः सिक्न एवं ङीपि असिक्न यसि चकारलोपि असिक्नि एवं पलिक्नि इति अत्र वार्तिककारे छन्दसि क्नम् एके इत्युक्तम् एके इति कथनेन नाम केचन छन्दसि असिक्नि पलिक्नि रूपं भवतः इति वदन्ति केचन तेन लोकेपि इमौ द्वौ शब्दौ प्रयुज्येते असिक्नि पलिक्नि इति यथा अमरकोशे असिक्नि स्यादवृद्धा या प्रेष्यान्तः पुरचारिणी या अंतःपुरचारिणी प्रेष्या भवति अवृद्धा तस्याः नाम असिक्नी इति असिक्नी स्यादवृद्धा या प्रेष्यान्तः पुरचारिणी एतावत् लोकेपि असिक्नी इति प्रयोगः अस्ति एवं हरिवंशे असिक्नीमावहत् पत्नीं वीरणस्य प्रजापतेः असिक्नीं पत्नीम् अत्र लोकेपि असिक्नी शब्दः प्रयुज्यते इति अनन्तरं वृद्धा पलिक्नी प्राज्ञी तु इति अमरकोशः नाम पलिक्नी नाम वृद्धा असिक्नी पलिक्नी तत्र अवृद्धा अत्र तु वृद्धा इति एवं स्थिते अवदात इति शब्दः वर्तते तत्र प्रश्नः अस्ति यथा एत रोहित इत्यादिभ्यः ङीप् एवं नकारादेशस्य कृतः एनी रोहिणी तद्रीत्या अवदातशब्दविषयेपि इदं कार्यं प्रवर्तताम् इति चेत् सत्यं भोः अवदातशब्दः वर्णवाचकः नास्ति किन्तु विशुद्धवाची अवदातः इत्युक्ते विशुद्ध इत्यर्थः एतावता यथा शुक्ल कृष्ण रक्त श्यामादयः वर्णवाचकाः तद्रीत्या अयम् अवदातशब्दस्तु न वर्णवाचक इति हेतोः अत्र ङीम् नकारो न भवतः अवदाता इत्येव रूपम् अत्र नागेशोपाध्यायैः दीक्षितमतम् एवं रीत्या प्रतिपादितं शेखरे नितान्तानाम् इत्यत्र अकारः उच्चारणार्थः नितन्तानाम् इति पाठे ज्यस्त्वाभावः सौत्रः त्रीण्येतानीति अत्र एतशब्दस्य उपसर्जनत्वेपि तदन्तम् अनुपसर्जनमेव अनुपसर्जनात् इति च अत्र तदन्तविशेषणम् अत एव गृह्यवृत्तिकृता नारायणेन बहुव्रीहिं कृत्वा अनेन ङीप् इत्युक्तम् तदनुसारेण च इदम् इति दीक्षित महाशयानामशयः त्रीणि इति विषये अत्र वर्तते अत्र त्रीणि इति रूपस्य साधुत्वम् अङ्गीकृतं शेखरकारैः नागेशोपाध्येस्तु तन् निराकरिष्यति कथम् इति द्रक्ष्यामः वर्णानां तणिति नितान्तानां तान्तानाम् इत्यत्र तकार अकारः उच्चारणार्थः क्वचित् वर्तते नितन्तानाम् इति पाठः वर्तते
तत्र वस्तुतः निदन्तानां दकारः भवेत् जस्त्वाभावः सौत्रः एतावदेव। सम्प्रति दीक्षितमतं त्रीणि एतानि यस्याः इति बहुव्रीहिः इति कौमुदी। त्रीण्या च शलल्या इत्यत्र त्रीणि एतानि यस्या इति बहुव्रीहिः इति। बहुव्रीहिः इत्युक्ते अन्यपदार्थप्राधान्यं। समुदायः अनुपसर्जनमेव इति हेतोः तदन्तविशेषणं भवति, तेन बहुव्रीहावपि इदं सूत्रं प्रवर्तते। किं सूत्रं? वर्णादनदात्तोपधातुनः। प्रश्नः कः इत्युक्ते त्रीणि इति शब्दः, त्रीणि एतानि यस्याः सा। अत्र यद्यपि एतशब्दः श्रूयते किन्तु उपसर्जनीभूतः तत्र अर्थः प्रतीयते। तर्हि कथमत्र अनुपसर्जनात् अधिकारः वर्तते किल इति चेत् तत्र भोः त्रियेत इत्यत्र एतशब्दस्य उपसर्जनत्वेपि समुदायः अनुपसर्जनमेव इति हेतोः बहुव्रीहावपि इदं सूत्रं प्रवर्तते। अतएव प्रौढमनोरमायां लिखितम् उत्तरपदस्य उपसर्जनत्वेपि समुदायस्य अनुपसर्जनत्वं। कुत्र? त्रियेत इत्यत्र उत्तरपदस्य एत इति पदस्य उपसर्जनत्वेपि बहुव्रीहि समासे अन्यपदार्थस्य प्राधान्येन घटकपदार्थस्य एत इत्यस्य उपसर्जनत्वेपि समुदायस्य अनुपसर्जनत्वं तेन अत्र ङीप् नकारादेशस्य प्रवर्तते इति प्रौढमनोरमे उक्तम्। अतः त्रीणि इत्यत्र बहुव्रीहः अपि ङीप् नकारो भविष्यतः इति तेषाम् आशयः। सम्प्रति दीक्षितमतं निराकृतं नागेशोपाध्यायैः। परे तु टिड्ढाणै इत्यादौ गृह्यमाणविशेषणत्वस्य क्लृप्तत्वाच्च अत्रापि तथैव उचितम्। तत्र हि शस्त्री श्यामा इत्यादौ श्यामा शब्दः शस्त्र्यामेव उपमेयन्तु समासवाच्यम् इति पक्षे शस्त्री श्यामो देवदत्तः इत्यत्र ह्रस्वत्वं न सिद्ध्यति। यदि उपसर्जनस्येति ह्रस्वत्वं तदा कुम्भकपालोहिनी इत्यत्र अनुपसर्जनलक्षणः ईकारो न प्राप्नोति इत्युक्तम्। त्रीण्या इत्यस्य त्रिषु स्थानेषु एन्या इत्यर्थः बोध्यः इत्याहुः इति दीक्षितमतं निराकृतं नागेशोपाध्यायैः। निराकरणप्रकारः किञ्चित् विस्तरेण उच्यते। उपमानानि सामान्यवचनैः इति सूत्रभाष्यम्। तेन भाष्येण विरुद्धं वर्तते दीक्षितमतं। नाम तद्भाष्यं दीक्षितमतस्य प्रतिकूलं वर्तते, नागेशोपाध्यायस्य तु अनुकूलतया वर्तते। सम्प्रति अवश्यम् अत्र भाष्यग्रन्थः अध्येयः येन प्रकृतार्थः सुलभतया विज्ञास्यते। आदौ उपमानानि सामान्यवचने इति सूत्रे भाष्ये एवं वर्तते। किं पुनरिह उदाहरणम्? अस्य सूत्रस्य किमुदाहरणम् इति चेत् शस्त्री श्यामा इति उदाहरणं दत्तं। क्व पुनः अयं श्यामा शब्दो वर्तते समासे इति। यद्येवं शस्त्री श्यामः देवदत्तः इति न सिद्ध्यति। वस्तुतः अत्र शस्त्री इव श्यामा शस्त्री श्यामा इति। किन्तु प्रश्नः कृतः क्व पुनरयं श्यामा शब्दः वर्तते इति चेत् समासे इत्युक्तं। भोः शस्त्री श्यामा इति स्त्रियां क्लेशः नास्ति, किन्तु शस्त्री इव श्यामा नाम श्यामवर्णः यः भवति तत्र देवदत्तः तत्र कथम् इति चेत् भोः तत्रापि क्लेशः नास्ति। भवद्भिः उपमानानि सामान्यसूत्रेण समासः क्रियताम्। कर्ण अनन्तरं शस्त्री श्यामा इति आकारः श्रूयते टाप्। तस्य टापः गोस्त्रियोरुपसर्जनस्य इति सूत्रेण ह्रस्वः भविष्यति। तेन शस्त्री श्याम सुप्रत्ययर्थसर्गे च शस्त्री श्यामः इति सिद्ध्यति। सत्यं
यदि तर्हि उपसर्जनान् एवं जातीयकानि भवन्ति न एवं जातीयकानि इत्युक्ते टाबन्तशब्दस्यापि नाम समासे श्रूयमाणस्य उपसर्जनह्रस्वः क्रियते चेत् तित्तिरिकल्माषी कुम्भकपाललोहिनी अनुपसर्जनलक्षणः ईकारो न प्राप्नोति इति पुनः आक्षेपः। एवं तर्हि शस्त्र्यामेव शस्त्री शब्दः वर्तते, देवदत्तायां श्यामा शब्दः इति वस्तुतः भाष्यग्रन्थः एवं रीत्या वर्तते। सम्प्रति अस्य विवरणं द्रक्ष्यामः। यदा इतोपि किञ्चित् वर्तते भाष्ये, यदा शस्त्री शब्दः शस्त्र्यामेव श्यामा शब्दः श्यामायामेव वर्तते तदा समासेन उपमेयायाः देवदत्तायाः अभिधानं न प्राप्नोति पुनराक्षेपः भवतु। अथ श्यामा शब्दः देवदत्तायां चेत् वैयधिकरण्यात् समासो न स्यात्। यदि सामर्थ्यात् समासः तर्हि मृगीव चपला मृगचपला पुंवत्वं न स्यात्। एतावान् अत्र भाष्यग्रन्थः वर्तते। सम्प्रति विवरणं दीयते। अनेन आशयेन प्रश्नः कृतः आदौ किं पुनरुदाहरणम् इति। समाधानमुक्तं शस्त्री श्यामा इति। सूत्रे सामान्यवचनशब्देन साधारणधर्मविशिष्ट उपमेयार्थवृत्तिशब्दः भवति। यथा गुणवचनेन गुणोपसर्जन द्रव्यवाची गृह्यते। यत्र कुत्रापि गुणवाचकोऽयं शब्दः इत्युक्ते अत्र गुणः उपसर्जनं भवति, द्रव्यं प्रधानं भवति। गुणवचनः इत्युक्ते गुणोपसर्जनकद्रव्यवाची इत्यर्थः। यथा नीलः नाम नीलगुणः अस्य अस्ति इति नीलः, रक्तगुणः अस्य अस्ति इति रक्तः इति वत्। तदनन्तरं प्रश्नः कृतः यद्येवं नाम किं पुनरुदाहरणम् इत्युक्ते शस्त्री श्याम इति समाहितं। यद्येवं शस्त्री श्यामो देवदत्त इति न सिद्ध्यति, पुंसि न सिद्ध्यति। स्त्रीलिङ्गेन श्यामा शब्देन समासे सति ह्रस्वाभावे शस्त्री श्यामा इति वर्तते। रूपस्य असिद्धिः नाम शस्त्री श्यामः इति पुंलिङ्गे इष्टं रूपं तस्य असिद्धिः इत्याशयः। समाधानोक्तम् उपसर्जनस्य इत्येवं ह्रस्वत्वं भविष्यति। भोः गोस्त्रीयोरुपसर्जसूत्रं वर्तते, तेन अत्र ह्रस्वो भविष्यति। समासवाच्यत्वात् उपमेयं हि प्रधानं श्यामा शब्दार्थ उपसर्जनं भवति। एतावता समासवा उपमेयं प्रधानं भवति। तत्र अन्तः श्यामा इति शब्दः यः वर्तते सदुपसर्जनमेव इति हेतोः तत्र गोस्त्रीयोरुपसर्जनसूत्रेण ह्रस्वः भविष्यति। शस्त्री श्यामः देवदत्त इति सिद्ध्यत्येव इति चेत् एवं तर्हि तित्तरि कल्माषी कुम्भकपाललोहिनी इत्यत्र अनुपसर्जनलक्षणः ईकारः न प्राप्नोति इति शङ्का कृता। तित्तरि कल्माषी कल्माष इति शब्दः, कुम्भकपाललोहिनी कुम्भकपाललोहित इति शब्दः। अनुपसर्जनलक्षणः ईकारः न प्राप्नोति। तत् प्रकृते अस्माकम् अपेक्षितं वर्तते। अत्यन्तं प्रकृतं किम् इत्युक्ते इदमेव। यतोहि त्रीणि इति कथं निष्पन्नं भवति इत्युक्ते एवं रीत्या उक्तं, तदेव प्रकृते प्रस्तूयते। तित्तिरिकल्माषी कुम्भकपाललोहिनी इत्यत्र अनुपसर्जनलक्षणः ईकारः न प्राप्नोति, नाम तत्र न प्राप्नोति इति शङ्का। समासे कल्माष कुम्भकपाललोहितयोः उपसर्जनत्वं तेन अन्यतो ङीष् इति सूत्रेण वा वर्णादनुदात्तातोपधातुनि सूत्रेण वा ङीप् न ङीषपि न प्राप्नोति ङीपपि न प्राप्नोति। कुतः इत्युक्ते अत्र अनुपसर्जनात् अधिकारः वर्तते। भौतिकरीत्या कल्माष शब्दः उपसर्जनत्वेन स्वीकृतः वर्तते। कुम्भकपाललोहितशब्दः उपसर्जनत्वेन स्वीकृतः। अनुपसर्जनादेव ङीष्वा ङीब्वा, अतः प्रकृते ङीषपि न प्राप्नोति ङीवपि न प्राप्नोति इति पुनः शङ्का। अत्र उद्योतकाराः वदन्ति वर्णादनुदात्त इत्यादौ अनुपसर्जनस्य इति तदन्तविशेषणम्।
तेन तत्र ङी प्रवर्तते अतएव त्रीण्या च शरल्या इति सिद्ध्यति इति उद्योतकारैः किं कृतं भाष्यस्य विवरणं दत्तं किन्तु वस्तुतः भाष्यकाराणां हृदयं वयं परिशीलयामश्चेत् भाष्यस्य तु नात्र स्वरसः त्रेण्या इत्यादि तु आर्षं भाष्यकाराणां मते अनुपसर्जादिति तत्र तदन्तविशेषणं भवति इति नैव भवति किन्तु श्रूयमाणस्यैव तर्हि त्रीणि इति कथम् इति चेत् आर्षप्रयोगः कथं तत्र ङीप् कथं नकारादेश इत्युक्ते आर्षत्वात् नाम छन्दस्त्वात् इत्यर्थः एवञ्च अनुपसर्जादिति गृह्यमाणविशेषणमेव भवति तदन्तविशेषणं नैव भवति त्रीणि इत्यत्र किञ्च न बहुव्रीहिः अन्यो विषयः त्रीणि इत्यत्र दीक्षितमहाशयैः त्रीणि एतानि यस्यां सा इति बहुव्रीहिः उक्तः न किं तर्हि पूर्वम् एनि इति साधनीयम् एत इति प्रातिकं वर्णादनदात्तोपदातसूत्रेण ङि प्रकारस्य भवति एनि ततः त्रिषु एनि इत्यस्मिन् अर्थे सुप् सुपा इति सूत्रेण समासः क्रियते तेन त्रि एनि यणादेशकृते त्रीणिणत्वे त्रीणि इत्येवं रीत्या शब्दस्य साधुत्वं वक्तव्यं न तु दीक्षितोक्तरीत्या बहुव्रीहि समासं कृत्वा अनुपसर्जन तदन्तविशेषणमिति तेन ङीप् नकारादेशस्य प्रवर्तते यदुक्तं दीक्षितमहाशयैः तत्तु नाङ्गीक्रियते आर्षम् अत्र णत्वं वर्णात् किं प्रकृता गतिरनन्तरः इत्याद्युदात्तः अन्तोदात्त इति श्वेतो वाजी जायते इत्यादौ तथा पाठादिति भावः छन्दसि क्रमेके इति नादेश अपवादः तेन उत्सर्गसमानदेश अपवादाः इति न्यायात् तत् स्थानिकत्वं ङीप् संयोगशिष्टत्वं च अस्य बोध्यं विशुद्धवाची पाठे इति पाठेत् तत् प्रवृत्तिनिमित्तकः इत्यर्थः समानपदत्वाभावात् नाम त्रीणि इत्यत्र जावर्ते श्रूयतां नागेश सिद्धान्ते अथवा दीक्षित सिद्धान्ते वा नागेश सिद्धान्ते किं त्रिषु एनि इति अत्र णत्वस्य निमित्तं वर्तते त्रि इति पूर्वस्मिन् पदे नकारः वर्तते उत्तरपदे इदानीं रसाभ्यान्नोण समानपदे इति सूत्रं यत्र एकस्मिन्नेव पदे निमित्तं निमित्ति उभयं वर्तते तदानीमेव आदेशः प्रवर्तते प्रकृते निमित्तमेकत्र वर्तते निमित्ति अन्यत्र इति हेतोः अट्कुप्पानुमिति सूत्रेण णत्वं न प्राप्नोति भवतु पूर्वपदार्थसंज्ञायां गहिरसूत्रेण णत्वं कुर्मः इत्युक्ते सूत्रे स्पष्टं वर्तते पूर्वपदात् संज्ञायाम् अगः इति अत्र त्रीणि इति संज्ञा नास्ति इति हेतोः तेनापि सूत्रेण अत्र णत्वं वक्तुं न शक्यते तर्हि कथमत्र णत्वम् इत्युक्ते आर्षमेव णत्वम् आर्षम् इत्युक्ते ऋषिश्छन्दः ऋषिर्वेदः नाम छन्दस्त्वात् अत्र णत्वं भवति इति अयं प्रकटकः अनन्तरं प्रकृता नाम वर्णेति किं प्रकृत प्रकर्षेण कृता प्रकृत अत्र सर्वं निमित्तं वर्तते कथम् इत्युक्ते आदौ प्रक्रियां पश्यामः कुगतिप्रादयः इति सूत्रेण अत्र प्रशब्देन कृत इत्यस्य समासः क्रियते ततः उपसर्गाश्चाभिवर्जनम् इति फिट् सूत्रम् उपसर्गाश्चाभिवर्जनम् इति फिट् सूत्रेण प्र इति शब्दः आद्युदात्तः आद्युदात्तः इत्युक्ते शेषनिघातस्वरेण नाम अनुदात्तं पदमेकवर्ज्यमिति सूत्रेण प्रकृत इति शब्दः अत्र अन्तः अनुदात्तः भवति एतावत् किं जातम् अकारान्तत्वं वर्तते तोपधत्वं वर्तते अनुदात्तान्तं च वर्तते किन्तु अयं वर्णवाची नास्ति इति हेतोः अत्र न ङीप् नकारौ वर्णादित्युक्त अत्र इदं वार्यते एवं स्थिते श्वेत इति शब्दः वर्तते तत्रापि वर्णवाचे वर्तते तोपदः अस्ति अकारान्तः वर्तते किन्तु ङीप् नकारौ न भवतः कुतः इत्युक्ते घृतादीनाञ्च इति फिट् सूत्रेण अयम् अन्तोदात्तः भवति अन्तः अनुदात्तः नास्ति इति हेतोः अत्र ङीप् नकारौ न भवतः श्वेता इत्येव भवति असितफलितयोर्ण इत्युक्तत्वात् असिता फलित अत्र वस्तुतः
तत्र ङीप् नकारो प्राप्तौ किन्तु वार्तिकर्णे निषिद्धं तेन ङीप् नकारयोरभावे केवलं तावेव भवति असिता फलिता असितफलितयोर्न इति वचनेन अत्र जागृते श्रोतव्यं ङीप् नकारयोः निषेधः विहितः वस्तुतः अत्र असिता फलित इत्यत्र ङीप् प्राप्तः एवं नकारादेशः इति कार्यद्वयं प्राप्तमनेन सूत्रेण किन्तु असितफलितयोर्न इति निषेधः उक्तः अत्र जागृते श्रूयतां तदनन्तरं छन्दसि क्रमेके इति वचनं नाम अत्र वार्तिक छन्दसि क्रमेके नाम छन्दसि क्नम् एके वदन्ति एके केचन क्नम् वदन्ति इति अत्र प्रश्नः क्नम् इत्युक्ते कस्य स्थाने अयं भवति इत्युक्ते तकारस्य स्थाने क्ना इति कथम् इत्युक्ते किमपि नास्ति भोः वस्तुतः वर्णादनुदात्तातोपधातु अनैदसूत्रेण ता इत्यस्य स्थाने न आदेश उक्तः अतः उत्सर्गसमानदेशाः अपवादाः ये भवन्ति उत्सर्गस्य यः स्थानी तस्यैव स्थाने आदेशापि भविष्यन्ति तेन उत्सर्गस्य इत्युक्ते वर्णादनुदात्तातोपधातुसूत्रेण हि तस्य ता इत्यस्य स्थाने न भवति इत्युक्ते तत् समानदेशं ता इत्येव अत्र क्ना इत्यस्यापि स्थाने भवति तेन असिक्नी पलिक्नी इति भवति इति सत्यं केषां मते इदं भवति इत्युक्ते असम्भवे एव बाधकत्वम् इति वार्तिकाराणां मते उत्सर्गसमानदेश अपवादः इति न्यायः प्रवर्तते तन्न्यायानुसारेण अत्र ता इत्यस्य स्थाने क्नादेशः इति एवं स्थिते भाष्यकाराणां मते तु सत्यपि सम्भवे बाधनं भवति इति भाष्यकाराणां मते अयं न्यायः न प्रवर्तते तर्हि अयं न्यायः यदा न प्रवर्तते तर्हि क्न इति कस्य स्थाने आदेशः भवति इति चेत् एते वदन्ति भाष्यकाराणां मते एवं भवति नागेशोपाध्यायः वदन्ति छन्दसि क्रमेके इति वार्तिके वर्णादनुदात्तातोपधातोनः इति सूत्रात् ताः इत्यनुवृत्तिः स्वीक्रियते तेन किं भवति ता इत्यस्य स्थाने इति एवं रीत्यार्थः नाम अनुवृत्त्यार्थः प्रतिपादनीयः उत्सर्गसमानदेश अपवादः इति न्यायं समाश्रित्य वक्तुं न शक्यते अनन्तरं पूर्वमुक्तम् अवदात इति शब्दः यः वर्तते सर्वाणि निमित्तानि सन्ति किन्तु अयं वर्णवाची नास्ति इति हेतोः अत्र ङीं नकारो न भवतः इति तर्हि विशुद्धवाची अवदातशब्दस्तु न वर्णवाची किन्तु विशुद्धवाची इति कौमुदी विशुद्धिप्रवृत्तिनिमित्तकः अयं शब्दः अत्र प्रवृत्तिनिमित्तिः विशुद्धिः तादृशप्रवृत्तिनिमित्तकोऽयं शब्दः अवदातशब्दः अवदात अव उपसर्गपूर्वकात् दैप् शोधने स्पष्टं पश्यन्तु विशुद्धवाची इत्युक्तं दैप् शोधने इत्यस्मात् धातोः कर्मणि तप्रत्यये कृते अवदातशब्दः अवदातन्तु विमले मनोज्ञे सितपीतयोः हैमः अवदातशब्दः विमलम् इत्यस्मिन्नर्थे मनोज्ञे इत्यस्मिन्नर्थे सितपीत इति अर्थचतुष्टये वर्तते इति अत्र रमणीयः श्लोकः कश्चन तत्त्वं क्रमेण विदुषां करुणावदाते श्रद्धावतां हृदि पदं स्वयमादधाति श्रद्धावतां विदुषां करुणावदाते हृदि स्वयम् आदधाति इत्येवं रीत्या वर्तते करुणावदाते तत्त्वम् आदधाति अत्र पश्यन्तु तत्त्वं क्रमेण विदुषां करुणावदाते इत्युक्ते करुणया अवदाति इत्युक्ते विशुद्धे हृदि इत्यस्य विशेषम् अतः अवदातशब्दः विशुद्धिवाचकः इत्यत्र अयं श्लोकः प्रमाणतया स्वीक्रियते अवदातस्सितो गौरो वलक्षो धवलोऽर्जुनः इदानीं शङ्का भोः भवद्भिः उक्तम् अवदातशब्दः न वर्णवाची किन्तु विशुद्धवाची तत्र अवदातं तु विमले मनोज्ञे सितपीतयोः इत्येवं रीत्या हैमकोशः प्रदत्तः अनन्तरं विशुद्धवाची इति कश्चन श्लोकोऽपि उक्तः तत्त्वं क्रमेण दिशां करुणावदाते श्रद्धावतां हृदयपदं स्वयमादधाति सत्यं किन्तु अमरकोशे अवदाति शब्दः
श्वेतवर्णपर्यायेषु पठितः यथा अवदातस्सितो गौरो वलक्षो धवलोऽर्जुनः इदानीम् अमरकोशस्य का गतिः इति चेत् तत्र उच्यते विशुद्धसाधर्म्यात् तत्रापि तत्प्रवृत्तिसम्भवः इति। नाम विशुद्धसाधर्म्यं तत्र वर्तते इति हेतोः तत्प्रवृत्तिनिमित्तमादाय तत्र पठितं वस्तुतः अवदातशब्दस्तु नाम विशुद्धसाम्यं तत्र वर्तते इति। एतावता वर्णाद् अनुदात्तात् तोपधातुनिसूत्रार्थविचारः सम्पन्नः। इदानीम् अन्यतो ङीष् इति सूत्रस्य लघुव्याख्यानम् अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमविभागे 40तमं सूत्रमिदम् अन्यतः ङीष् इति पदविभागः। अत्र पूर्ववत् ज्ञाप्रातिपदिकात् स्त्रियाम् अनुपसर्जनसूत्रत्रयम् अधिक्रियते, वर्णात् अनुदातात् इति च अनुवर्तते। अन्यशब्दः पूर्वस्थतोपधपरामर्शकः अन्यतो ङीष् इत्युक्तम्। अन्यशब्दः नाम इत्युक्ते प्रतियोगी। कस्मात् अन्यत् इत्युक्ते पूर्वसूत्रस्थतोपधात् अन्यत् पूर्वसूत्रतोपधपदस्य परामर्शकः भवति अयम् अन्यशब्दः नाम तोपदभिन्नात् इत्यर्थः। तथा च तोपदभिन्नात् वर्णवाचिनः अनुदात्तान्तात् प्रातिपदिकात् ङीष् स्यात्। पूर्वसूत्रेण तोपधे सति ङीष् नकारः उक्तः, अत्र तु तोपदभिन्ने। यथा कल्माशी सारंगी स्पष्टं वर्तते। कल्माश सर्वाणि निमित्तानि सन्ति, तोपधः नास्ति इति पूर्वसूत्रं न प्रवर्तते। अनेन सूत्रेण ङीष् भवति कल्माश इ यस्य चकर कल्माशी एवं सारंगी। लघावन्ते द्वयोश्च बहुवचो गुरुः इति फिट् सूत्रेण इमौ द्वौ शब्दौ मध्योदात्तौ। मध्योदात्तौ इत्युक्ते अन्तः अनुदात्तः वर्तते हेतोः इदं कार्यं प्रवर्तते। अनुदात्तं पदमेकवर्ज्यमिति अनुदात्तान्तत्वात् ङीष्। चित्रं कर्मीरकल्माशशबलैताश्च कर्बोरे इति कोशः। तत् कोशवचनानुसारेण अयं कल्माशशब्दः वर्णवाची। चातके हरिणे पुंसि सारङ्गशबले त्रिषु एवं सारङ्ग इति शब्दः अपि शबलवर्णवाची इति। चातकः इत्यर्थे हरिणः इत्यर्थे ये पुंलिङ्गे भवति सारङ्गः इति। शबलम् इत्यस्मिन् अर्थे वर्णवाचित्वे तु त्रिषु भवति। नाम सारङ्गं सारङ्गः सारङ्गी त्रिषु भवति इति। नाम नानावर्णयुतवर्णवाचकौ इमौ। नाम बहूनां वर्णानां योजने यः वर्णः दृश्यते तत्र कल्माशशब्दः एवं सारङ्गशब्दस्य वर्तते। अत्र शेखरकाराः अन्यतो सन्निधानात् व्याख्यानाच्च तोपधस्यैव प्रतियोगित्वेन अन्वयः इत्याह तोपदभिन्नादिति। वर्णात् किं खट्वा इति। खट्वा शब्दः ग्रामादीनां च इति अन्तोदात्तः, अतः शेषनिघातेन अनुदात्तान्तत्वेपि न वर्णवाच्यतः ङीष् न भवति। एतावता अयं प्रकटकः समाप्तः। सम्प्रति षिद्गौरादिभ्यः सूत्रस्य लघुव्याख्यानम्। षिद्गौरादिभ्यः च द्विपदं सूत्रमिदम्। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमपदे चतुर्थं सूत्रमिदम्। अत्र षिद्गौरादिभिः इत्यत्र षु इत् यस्मिन् तत् षित् बहुव्रीः। गौरः आदिः यस्मिन् सः गौरादिः। षित् च गौरादिश्च षिच्च गौरादयश्च षिद्गौरादयः तेभ्यः षिद्गौरादिभ्यः इति बहुव्रीः द्वयगर्भितद्वन्द्वसमासः। पूर्ववत् ज्ञाप्रातिपदिकात् स्त्रियानुपसर्जनसूत्रत्रयम् अधिक्रियते। अन्यतो ङीष् इति सूत्रात् ङीष् इति पदमवर्तते। षिद्भ्यः गौरादिभ्यश्च स्त्रियां ङीष् स्यात् सूत्रार्थः। उदाहरणं षितः उदाहरणं नर्तकी। कथं नर्तक इति प्रातिपदिकं तत्र षित् भवति। कथम् इत्युक्ते नृति गात्रविक्षेपे इत्यस्मात् धातुः शिल्पिनि श्वन् सूत्रेण श्वन्। नृति इत्यत्र ईकारसर्वबन्धलोपे नृत्, श्वन्नु प्रत्यये शकारणकारलोपे व नृ वु। लघुपदगुणे सति नर्तु वु युवर्णाको नर्तक। नाम लघुपदगुणे नर्तक। किं जातं नर्तक इति अत्र षिद् भवति इति हेतोः प्रकृतसूत्रेण षित्वं निमित्तत्वेन आश्रित्य ङीषि सति नर्तकी। एवं गौरादिगणे आद्यः शब्दः गौर इति वर्तते, तेन ङीष् भवति गौरी। गौर इति शब्दात् ङीष् तु पूर्वसूत्रेण सिद्ध्यति किल इति चेत् न। कुतः इत्युक्ते गौरः वर्णवाची किन्तु ग्रामादीनाञ्च इति अन्तोदात्तः पूर्वसूत्रत्र न प्रवर्तते। अनन्तरम् एवं स्थिते गौरादिगणे अनडुहि इति शब्दः अनड्वाहि इति। तेन आमनुडः स्त्रियां वा अनडुः इति प्रातिपदिकं। विकल्पेन आम् अनडुः आम् मित्वात् अन्त्यादच परो भवति अनडुः अनड्
आह यणादेशे सति अनडुः अनड्वाहि तदभावे अनडुहि इति एतावत् अनडुः इत्यस्मात् अनड्वाहि इत्यस्मात् च अत्र ङीष् प्रत्ययः भवति अनडुहि अनड्वाहि अनकारान्तत्वात् जातेर्स्त्री संयोगादाख्यमित्यनयोः न प्रवृत्तिः नाम अनडुः इति शब्दः गौरादिगणे अनडुः इति शब्दः पठितः वस्तुतः अयम् अकारान्तः नास्ति जातेरस्त्री सूत्रेण न प्रवर्तते नाम यद्यपि अनडुः शब्दः जातिवाचकः तेनैव सूत्रेण सिद्ध्यति किल इति चेत् अकारान्तः यन्नास्ति तत्सूत्रं जातिर्सूत्रं कुत्र प्रवर्तते अकारान्ते भवतु पुंयोदाख्यायितसूत्रेणापि अतएव कारणं न प्रवर्तते तदपि सूत्रम् अकारान्त एव एतावत् अनडुः इति शब्दस्य अनकारान्तत्वात् जातेरस्त्री विषयादयोपधान सूत्रेण वा पुंयोगादाख्यं सूत्रेण ङीष् अप्राप्त इति हेतोः अनेन तत्र गौरादिगणे अनयोर्द्वयोः शब्दयोः निवेशः अतः गौरादिगणे पठितत्वात् एताभ्यां द्वाभ्यां ङीष् प्रत्ययो भवति नर्तकी इति शिल्पिनिष्वन् गौरशब्दः वर्णवाच्यपि अन्तोदात्त इति इह पाठः अनड्वाहि इति आमृढः स्त्रियां वा इति वचनात् पक्षे आम् एतदाश्रयः पूर्वत्र स्पष्टतया उक्तः सम्प्रति पाठस्य सारः एतावत् अस्मिन् पाठे वर्णादनदात्तात्वोपधातोनः अन्यतो ङीष् षित् गौरादिभ्यश्च इति सूत्रत्रयस्य लघुव्याख्यानम् एवं शेखररीत्या तत्र अर्थविचारः कृतः विशिष्य वर्णादनदात्तात्वोपधानसूत्रार्थविचारवेलायाम् उपमानान् सामान्यविनयसूत्रस्य भाष्यग्रन्थः तत्र प्रस्तुतः इति एतावत् अयं पाठः समाप्तः शम्